अथ मंगलाष्टकम्। लक्ष्मीर्यस्य परिग्रह कमलभूः सूनुर्गरुत्मान् रथः पौत्रश्चन्द्र विभूषणः सुरगुरुः शेषश्च शय्या पुनः ब्रह्माण्डं वरमन्दिरं सुरगणा यस्य प्रभो सेवकाः सत्रैलोक्य कुटुम्बपालनपरः कुर्याद् हरिर्मङ्गलम्। ब्रह्मा वायुगिरीशेषगरुडा देवेन्द्रकामो गुरुः चन्द्रार्कौ वरुणानलौ मनुयमौ वित्तेश विघ्नेश्वरौ नासत्यौ निरुतिर्मरुद्गणयुताः पर्जन्यमित्रादयः सस्त्रीकाः सुरपुङ्गवाः प्रतिदिनं कुर्वन्तु नो मङ्गलम्। विश्वामित्रपराशरौर्वभृगवोऽगस्त्यपुलस्त्य क्रतुः श्रीमानत्रिमरीच्युतथ्यपुलहाः शक्तिर्वसिष्ठोऽङ्गिराः माण्डव्यो जमदग्निगौतम भरद्वाजादयस्तापसाः श्रीमद्विष्णुपदाम्बुजैकशरणाः कुर्वन्तु नो मङ्गलम्। मां धाता नहुशोऽम्बरीशसगरौ राजा पृथुर्हैहयः श्रीमान् धर्मसुतो नलो दशरथो रामो ययातिर्यदुः इक्ष्वाकुश्च विभीषणश्च भरतश्चोत्तानपादध्रुवौ इत्याद्या भुवि भूभुजश्च सततं कुर्वन्तु नो मङ्गलम्। श्रीमेरुर्हिमवांश्च मन्दरगिरिः कैलासशैलस्तथा माहेन्द्रो मलयश्च विन्ध्यनिषधौ सिंहस्तथारैवतः सह्याद्रिर्वरगन्धमादनगिरिः मैनाकगोमन्तकौ इत्याद्या भुवि भूधराश्च सततं कुर्वन्तु नो मङ्गलम्। गङ्गा सिन्धुसरस्वती च यमुना गोदावरी नर्मदा कृष्णा भीमरथी च फल्गुसरयू श्रीगण्डकी गोमती कावेरी कपिला प्रयागकिटिजा नेत्रावतीत्यादयो नद्यश्रीहरिपादपङ्कजभवाः कुर्वन्तु नो मङ्गलम्। वेदाश्चोपनिषद्गणाश्च विविधाः साङ्गा पुराणान्विताः वेदान्ता अपि मन्त्रतन्त्रसहितास्तर्कास्मृतीनां गणाः काव्यालङ्कृतिनीतिनाटकयुताः शब्दाश्च नानाविधाः श्रीविष्णोः गुणनामकीर्तनपराः कुर्वन्तु नो मङ्गलम्। आदित्यादिनवग्रहाः शुभकराः मेषादयो राशयो
नक्षत्राणि सयोगकाश्च तिथयः तद्देवतास्तद्गणाः मासाब्दा ऋतवस्तथैव दिवसाः संध्यास्तथा रात्रयः सर्वे स्थावर जंगमाः प्रतिदिनं कुर्वन्तु नो मंगलम् इत्येतद्वरमंगलाष्टकमिदं श्री राजराजेश्वरेणाख्यातं जगतां अभीष्टफलदं सर्वाशुभध्वंसनम् मांगल्यादि शुभक्रियासु सततं संध्यासु वाय पठेत धर्मार्थादि समस्त वांछित फलं प्राप्नोत्यसो मानवः तदेव लग्नं सुदिनं तदेव ताराबलं चंद्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि मंगलं भगवान् विष्णुः मंगलं मधुसूदनः मंगलं देवकी पुत्रो मंगलं गरुडध्वजः मंगलं देवकी पुत्रो मंगलं गरुडध्वजः आ आ आ इति श्री राजराजेश्वर यति कृतं मंगलाष्टकम्।